श्रीस्वर्णाकर्षणभैरवस्तोत्रम्। ॐ नमस्तेऽस्तु भैरवाय ब्रह्मविष्णुशिवात्मने नमः त्रैलोक्यवन्द्याय वरदाय परात्मने रत्नसिंहासनस्थाय दिव्याभरणशोभिने नमस्तेऽनेकहस्ताय ह्यनेकशिरसे नमः। नमस्तेऽनेकनेत्राय ह्यनेकविभवे नमः। नमस्तेऽनेककण्ठाय ह्यनेकान्ताय ते नमः। नमोऽस्त्वनेकैश्वर्याय ह्यनेकदिव्यतेजसे अनेकायुधयुक्ताय ह्यनेकसुरसेविने अनेकगुणयुक्ताय महादेवाय ते नमः। नमो दारिद्र्यकालाय महासम्पत्प्रदायिने श्रीभैरवीप्रयुक्ताय त्रिलोकेशाय ते नमः। दिगंबर नमस्तुभ्यं दिगीशाय नमो नमः। नमोऽस्तु दैत्यकालाय पापकालाय ते नमः। सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे। अजिताय नमस्तुभ्यं जितामित्राय ते नमः। नमस्ते रुद्रपुत्राय गणनाथाय ते नमः। नमस्ते वीरवीराय महावीराय ते नमः। नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः। नमस्ते घोरघोराय विश्वघोराय ते नमः। नमः उग्राय शान्ताय भक्तेभ्यः शान्तिदायिने गुरवे सर्वलोकानां नमः प्रणवरूपिणे। नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः। नमस्ते कामराजाय योषित्कामाय ते नमः। दीर्घमायास्वरूपाय महामायापते नमः। सृष्टिमायास्वरूपाय विसर्गाय सम्यायिने रुद्रलोकेशपूज्याय ह्यापदुद्धारणाय च नमो जामलबद्धाय सुवर्णाकर्षणाय ते नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलनकर्मठाय ह्यलक्ष्म्या सर्वदा नमः। नमो लोकत्रेशाय स्वानन्दनिहिताय ते नमः। श्रीबीजरूपाय सर्वकामप्रदायिने नमो महाभैरवाय श्रीरूपाय नमो नमः। धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः। नमः प्रसन्नरूपाय ह्यादिदेवाय ते नमः। नमस्ते मन्त्ररूपाय नमस्ते रत्नरूपिणे नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः। नमः सुवर्णवर्णाय महापुण्याय ते नमः। नमः शुद्धाय बुद्धाय नमः संसारतारिणे नमो देवाय गुह्याय प्रबलाय नमो नमः। नमस्ते बलरूपाय परेषां बलनाशिने नमस्ते स्वर्गसंस्थाय नमो भूर्लोकवासिने नमः पातालवासाय निराधाराय ते नमः। नमो नमः स्वतन्त्राय ह्यनन्ताय नमो नमः। द्विभुजाय नमस्तुभ्यं भुजत्रयसुशोभिने नमोऽणिमादिसिद्धाय स्वर्णहस्ताय ते नमः। पूर्णचन्द्रप्रतीकाश वदनाम्भोजशोभिने नमस्ते स्वर्णरूपाय स्वर्णालङ्कारशोभिने नमः स्वर्णाकर्षणाय। स्वर्णाभाय च ते नमः। नमस्ते स्वर्णकण्ठाय स्वर्णालङ्कारधारिणे स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः। नमः स्वर्णाभपाराय स्वर्णकाञ्चीसुशोभिने नमस्ते स्वर्णजङ्घाय भक्तकामदुघात्मने नमस्ते स्वर्णभक्तानां कल्पवृक्षस्वरूपिणे चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने कल्पद्रुमाधः संस्थाय बहुस्वर्णप्रदायिने भयकालाय भक्तेभ्यः सर्वाभीष्टप्रदायिने नमो हेमाद्रिकर्षाय भैरवाय नमो नमः। स्तवेनानेन सन्तुष्टो भवलोकेश भैरव पश्य मां करुणाविष्ट शरणागतवत्सल श्रीभैरवधनाध्यक्ष शरणं त्वां भजाम्यहम्। प्रसीद सकलान् कामान् प्रयच्छ मम सर्वदा। ॐ नमस्तेऽस्तु भैरवाय ब्रह्मविष्णुशिवात्मने नमः त्रैलोक्यवन्द्याय वरदाय परात्मने रत्नसिंहासनस्थाय दिव्याभरणशोभिने नमस्तेऽनेकहस्ताय ह्यनेकशिरसे नमः। नमस्तेऽनेकनेत्राय ह्यनेकविभवे नमः। नमस्तेऽनेककण्ठाय ह्यनेकान्ताय ते नमः। नमोऽस्त्वनेकैश्वर्याय ह्यनेकदिव्यतेजसे अनेकायुधयुक्ताय ह्यनेकसुरसेविने अनेकगुणयुक्ताय महादेवाय ते नमः। नमो दारिद्र्यकालाय महासम्पत्प्रदायिने श्रीभैरवीप्रयुक्ताय त्रिलोकेशाय ते नमः। दिगंबर नमस्तुभ्यं दिगीशाय नमो नमः। नमोऽस्तु दैत्यकालाय पापकालाय ते नमः। सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे अजिताय नमस्तुभ्यं जितामित्राय ते नमः। नमस्ते रुद्रपुत्राय गणनाथाय ते नमः। नमस्ते वीरवीराय महावीराय ते नमः। नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः। नमस्ते घोरघोराय विश्वघोराय ते नमः। नमः उग्राय शान्ताय भक्तेभ्यः शान्तिदायिने गुरवे सर्वलोकानां नमः प्रणवरूपिणे। नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः। नमस्ते कामराजाय योषित्कामाय ते नमः। दीर्घमायास्वरूपाय महामायापते नमः। सृष्टिमायास्वरूपाय विसर्गाय सम्यायिने रुद्रलोकेशपूज्याय ह्यापदुद्धारणाय च नमो जामलबद्धाय सुवर्णाकर्षणाय ते नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलनकर्मठाय ह्यलक्ष्म्या सर्वदा नमः। नमो लोकत्रेशाय स्वानन्दनिहिताय ते नमः। श्रीबीजरूपाय सर्वकामप्रदायिने नमो महाभैरवाय श्रीरूपाय नमो नमः। धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः। नमः प्रसन्नरूपाय ह्यादिदेवाय ते नमः। नमस्ते मन्त्ररूपाय नमस्ते रत्नरूपिणे। नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः। नमः सुवर्णवर्णाय महापुण्याय ते नमः। नमः शुद्धाय बुद्धाय नमः संसारतारिणे। नमो देवाय गुह्याय प्रबलाय नमो नमः। नमस्ते बलरूपाय परेषां बलनाशिने। नमस्ते स्वर्गसंस्थाय नमो भूर्लोकवासिने। नमः पातालवासाय निराधाराय ते नमः। नमो नमः स्वतन्त्राय ह्यनन्ताय नमो नमः। द्विभुजाय नमस्तुभ्यं भुजत्रयसुशोभिने। नमोऽणिमादिसिद्धाय स्वर्णहस्ताय ते नमः। पूर्णचन्द्रप्रतीकाश वदनाम्भोजशोभिने। नमस्ते स्वर्णरूपाय स्वर्णालङ्कारशोभिने। नमः स्वर्णाकर्षणाय स्वर्णाभाय च ते नमः। नमस्ते स्वर्णकण्ठाय स्वर्णालङ्कारधारिणे। स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः। नमः स्वर्णाभपाराय स्वर्णकाञ्चीसुशोभिने। नमस्ते स्वर्णजङ्घाय भक्तकामदुघात्मने। नमस्ते स्वर्णभक्तानां कल्पवृक्षस्वरूपिणे। चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने। कल्पद्रुमाधः संस्थाय बहुस्वर्णप्रदायिने। भयकालाय भक्तेभ्यः सर्वाभीष्टप्रदायिने। नमो हेमाद्रिकर्षाय भैरवाय नमो नमः। स्तवेनानेन सन्तुष्टो भवलोकेश भैरव। पश्य मां करुणाविष्ट शरणागतवत्सल। श्रीभैरवधनाध्यक्ष शरणं त्वां भजाम्यहं। प्रसीद सकलान् कामान् प्रयच्छ मम सर्वदा। ॐ नमस्तेऽस्तु भैरवाय ब्रह्मविष्णुशिवात्मने। नमः त्रैलोक्यवन्द्याय वरदाय परात्मने। रत्नसिंहासनस्थाय दिव्याभरणशोभिने। नमस्तेऽनेकहस्ताय ह्यनेकशिरसे नमः। नमस्तेऽनेकनेत्राय ह्यनेकविभवे नमः। नमस्तेऽनेककण्ठाय ह्यनेकान्ताय ते नमः। नमोऽस्त्वनेकैश्वर्याय ह्यनेकदिव्यतेजसे। अनेकायुधयुक्ताय ह्यनेकसुरसेविने। अनेकगुणयुक्ताय महादेवाय ते नमः। नमो दारिद्र्यकालाय महासम्पत्प्रदायिने। श्रीभैरवीप्रयुक्ताय त्रिलोकेशाय ते नमः। दिगम्बर नमस्तुभ्यं दिगीशाय नमो नमः। नमोऽस्तु दैत्यकालाय पापकालाय ते नमः। सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे। अजिताय नमस्तुभ्यं जितामित्राय ते नमः। नमस्ते रुद्रपुत्राय गणनाथाय ते नमः। नमस्ते वीरवीराय महावीराय ते नमः। नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः। नमस्ते घोरघोराय विश्वघोराय ते नमः। नमः उग्राय शान्ताय भक्तेभ्यः शान्तिदायिने। गुरवे सर्वलोकानां नमः प्रणवरूपिणे। नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः। नमस्ते कामराजाय योषित्कामाय ते नमः। दीर्घमायास्वरूपाय महामायापते नमः। सृष्टिमायास्वरूपाय विसर्गाय सम्यायिने रुद्रलोकेशपूज्याय ह्यापदुद्धारणाय च नमो जामलबद्धाय सुवर्णाकर्षणाय ते नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलनकर्मठाय ह्यलक्ष्म्या सर्वदा नमः। नमो लोकत्रेशाय स्वानन्दनिहिताय ते नमः श्रीबीजरूपाय सर्वकामप्रदायिने नमो महाभैरवाय श्रीरूपाय नमो नमः। धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः। नमः प्रसन्नरूपाय ह्यादिदेवाय ते नमः। नमस्ते मन्त्ररूपाय नमस्ते रत्नरूपिणे नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः। नमः सुवर्णवर्णाय महापुण्याय ते नमः। नमः शुद्धाय बुद्धाय नमः संसारतारिणे नमो देवाय गुह्याय प्रबलाय नमो नमः। नमस्ते बलरूपाय परेषां बलनाशिने नमस्ते स्वर्गसंस्थाय नमो भूर्लोकवासिने नमः पातालवासाय निराधाराय ते नमः। नमो नमः स्वतन्त्राय ह्यनन्ताय नमो नमः। द्विभुजाय नमस्तुभ्यं भुजत्रयसुशोभिने नमोऽणिमादिसिद्धाय स्वर्णहस्ताय ते नमः। पूर्णचन्द्रप्रतीकाश वदनाम्भोजशोभिने नमस्ते स्वर्णरूपाय स्वर्णालङ्कारशोभिने नमः स्वर्णाकर्षणाय स्वर्णाभाय च ते नमः। नमस्ते स्वर्णकण्ठाय स्वर्णालङ्कारधारिणे स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः। नमः स्वर्णाभपाराय स्वर्णकाञ्चीसुशोभिने नमस्ते स्वर्णजङ्घाय भक्तकामदुघात्मने नमस्ते स्वर्णभक्तानां कल्पवृक्षस्वरूपिणे चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने कल्पद्रुमाधः संस्थाय बहुस्वर्णप्रदायिने भयकालाय भक्तेभ्यः सर्वाभीष्टप्रदायिने नमो हेमाद्रिकर्षाय भैरवाय नमो नमः। स्तवेनानेन सन्तुष्टो भवलोकेश भैरव पश्य मां करुणाविष्ट शरणागतवत्सल श्रीभैरवधनाध्यक्ष शरणं त्वां भजाम्यहं। प्रसीद सकलान् कामान् प्रयच्छ मम सर्वदा। ॐ नमस्तेऽस्तु भैरवाय ब्रह्मविष्णुशिवात्मने नमः त्रैलोक्यवन्द्याय वरदाय परात्मने रत्नसिंहासनस्थाय दिव्याभरणशोभिने नमस्तेऽनेकहस्ताय ह्यनेकशिरसे नमः। नमस्तेऽनेकनेत्राय ह्यनेकविभवे नमः। नमस्तेऽनेककण्ठाय ह्यनेकान्ताय ते नमः। नमोऽस्त्वनेकैश्वर्याय ह्यनेकदिव्यतेजसे अनेकायुधयुक्ताय ह्यनेकसुरसेविने अनेकगुणयुक्ताय महादेवाय ते नमः। नमो दारिद्र्यकालाय महासम्पत्प्रदायिने श्रीभैरवीप्रयुक्ताय। त्रिलोकेशाय ते नमः। दिगंबर नमस्तुभ्यं दिगीशाय नमो नमः। नमोऽस्तु दैत्यकालाय पापकालाय ते नमः। सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे। अजिताय नमस्तुभ्यं जितामित्राय ते नमः। नमस्ते रुद्रपुत्राय गणनाथाय ते नमः। नमस्ते वीरवीराय महावीराय ते नमः। नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः। नमस्ते घोरघोराय विश्वघोराय ते नमः। नमः उग्राय शान्ताय भक्तेभ्यः शान्तिदायिने गुरवे सर्वलोकानां नमः प्रणवरूपिणे। नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः। नमस्ते कामराजाय योषित्कामाय ते नमः। दीर्घमायास्वरूपाय महामायापते नमः। सृष्टिमायास्वरूपाय विसर्गाय सम्यायिने रुद्रलोकेशपूज्याय ह्यापदुद्धारणाय च नमो जामलबद्धाय सुवर्णाकर्षणाय ते नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलनकर्मठाय ह्यलक्ष्म्या सर्वदा नमः। नमो लोकत्रेशाय स्वानन्दनिहिताय ते नमः। श्रीबीजरूपाय सर्वकामप्रदायिने नमो महाभैरवाय श्रीरूपाय नमो नमः। धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः। नमः प्रसन्नरूपाय ह्यादिदेवाय ते नमः। नमस्ते मन्त्ररूपाय नमस्ते रत्नरूपिणे नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः। नमः सुवर्णवर्णाय महापुण्याय ते नमः। नमः शुद्धाय बुद्धाय नमः संसारतारिणे नमो देवाय गुह्याय प्रबलाय नमो नमः। नमस्ते बलरूपाय परेषां बलनाशिने नमस्ते स्वर्गसंस्थाय नमो भूर्लोकवासिने नमः पातालवासाय निराधाराय ते नमः। नमो नमः स्वतन्त्राय ह्यनन्ताय नमो नमः। द्विभुजाय नमस्तुभ्यं भुजत्रयसुशोभिने नमोऽणिमादिसिद्धाय स्वर्णहस्ताय ते नमः। पूर्णचन्द्रप्रतीकाश वदनाम्भोजशोभिने नमस्ते स्वर्णरूपाय स्वर्णालङ्कारशोभिने नमः स्वर्णाकर्षणाय स्वर्णाभाय च ते नमः। नमस्ते स्वर्णकण्ठाय स्वर्णालङ्कारधारिणे स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः। नमः स्वर्णाभपाराय स्वर्णकाञ्चीसुशोभिने नमस्ते स्वर्णजङ्घाय भक्तकामदुघात्मने नमस्ते स्वर्णभक्तानां कल्पवृक्षस्वरूपिणे चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने कल्पद्रुमाधः संस्थाय बहुस्वर्णप्रदायिने भयकालाय भक्तेभ्यः सर्वाभीष्टप्रदायिने नमो हेमाद्रिकर्षाय भैरवाय नमो नमः। स्तवेनानेन सन्तुष्टो भवलोकेश भैरव पश्य मां करुणाविष्ट शरणागतवत्सल। श्रीभैरवधनाध्यक्ष शरणं त्वां भजाम्यहं। प्रसीद सकलान् कामान् प्रयच्छ मम सर्वदा। ॐ नमस्तेऽस्तु भैरवाय ब्रह्मविष्णुशिवात्मने नमः त्रैलोक्यवन्द्याय वरदाय परात्मने। रत्नसिंहासनस्थाय दिव्याभरणशोभिने नमस्तेऽनेकहस्ताय ह्यनेकशिरसे नमः। नमस्तेऽनेकनेत्राय ह्यनेकविभवे नमः। नमस्तेऽनेककण्ठाय ह्यनेकान्ताय ते नमः। नमोऽस्त्वनेकैश्वर्याय ह्यनेकदिव्यतेजसे अनेकायुधयुक्ताय ह्यनेकसुरसेविने अनेकगुणयुक्ताय महादेवाय ते नमः। नमो दारिद्र्यकालाय महासम्पत्प्रदायिने श्रीभैरवीप्रयुक्ताय त्रिलोकेशाय ते नमः। दिगंबर नमस्तुभ्यं दिगीशाय नमो नमः। नमोऽस्तु दैत्यकालाय पापकालाय ते नमः। सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे। अजिताय नमस्तुभ्यं जितामित्राय ते नमः। नमस्ते रुद्रपुत्राय गणनाथाय ते नमः। नमस्ते वीरवीराय महावीराय ते नमः। नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः। नमस्ते घोरघोराय विश्वघोराय ते नमः। नमः उग्राय शान्ताय भक्तेभ्यः शान्तिदायिने गुरवे सर्वलोकानां नमः प्रणवरूपिणे। नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः। नमस्ते कामराजाय योषित्कामाय ते नमः। दीर्घमायास्वरूपाय महामायापते नमः। सृष्टिमायास्वरूपाय विसर्गाय सम्यायिने रुद्रलोकेशपूज्याय ह्यापदुद्धारणाय च नमो जामलबद्धाय सुवर्णाकर्षणाय ते नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलनकर्मठाय ह्यलक्ष्म्या सर्वदा नमः। नमो लोकत्रेशाय स्वानन्दनिहिताय ते नमः। श्रीबीजरूपाय सर्वकामप्रदायिने नमो महाभैरवाय श्रीरूपाय नमो नमः। धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः। नमः प्रसन्नरूपाय ह्यादिदेवाय ते नमः। नमस्ते मन्त्ररूपाय नमस्ते रत्नरूपिणे नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः। नमः सुवर्णवर्णाय महापुण्याय ते नमः। नमः शुद्धाय बुद्धाय नमः संसारतारिणे नमो देवाय गुह्याय प्रबलाय नमो नमः। नमस्ते बलरूपाय परेषां बलनाशिने नमस्ते स्वर्गसंस्थाय नमो भूर्लोकवासिने नमः पातालवासाय निराधाराय ते नमः। नमो नमः स्वतन्त्राय ह्यनन्ताय नमो नमः। द्विभुजाय नमस्तुभ्यं भुजत्रयसुशोभिने नमोऽणिमादिसिद्धाय स्वर्णहस्ताय ते नमः। पूर्णचन्द्रप्रतीकाश वदनाम्भोजशोभिने नमस्ते स्वर्णरूपाय स्वर्णालङ्कारशोभिने नमः स्वर्णाकर्षणाय स्वर्णाभाय च ते नमः। नमस्ते स्वर्णकण्ठाय स्वर्णालङ्कारधारिणे स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः। नमः स्वर्णाभपाराय स्वर्णकाञ्चीसुशोभिने नमस्ते स्वर्णजङ्घाय भक्तकामदुघात्मने। नमस्ते स्वर्णभक्तानां कल्पवृक्षस्वरूपिणे चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने। कल्पद्रुमाधः संस्थाय बहुस्वर्णप्रदायिने भयकालाय भक्तेभ्यः सर्वाभीष्टप्रदायिने। नमो हेमाद्रिकर्षाय भैरवाय नमो नमः। स्तवेनानेन सन्तुष्टो भवलोकेश भैरव पश्य मां करुणाविष्ट शरणागतवत्सल। श्रीभैरवधनाध्यक्ष शरणं त्वां भजाम्यहं। प्रसीद सकलान् कामान् प्रयच्छ मम सर्वदा। ॐ नमस्तेऽस्तु भैरवाय ब्रह्मविष्णुशिवात्मने नमः त्रैलोक्यवन्द्याय वरदाय परात्मने। रत्नसिंहासनस्थाय दिव्याभरणशोभिने नमस्तेऽनेकहस्ताय ह्यनेकशिरसे नमः। नमस्तेऽनेकनेत्राय ह्यनेकविभवे नमः। नमस्तेऽनेककण्ठाय ह्यनेकान्ताय ते नमः। नमोऽस्त्वनेकैश्वर्याय ह्यनेकदिव्यतेजसे अनेकायुधयुक्ताय ह्यनेकसुरसेविने अनेकगुणयुक्ताय महादेवाय ते नमः। नमो दारिद्र्यकालाय महासम्पत्प्रदायिने श्रीभैरवीप्रयुक्ताय त्रिलोकेशाय ते नमः। दिगंबर नमस्तुभ्यं दिगीशाय नमो नमः। नमोऽस्तु दैत्यकालाय पापकालाय ते नमः। सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे। अजिताय नमस्तुभ्यं जितामित्राय ते नमः। नमस्ते रुद्रपुत्राय गणनाथाय ते नमः। नमस्ते वीरवीराय महावीराय ते नमः। नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः। नमस्ते घोरघोराय विश्वघोराय ते नमः। नमः उग्राय शान्ताय भक्तेभ्यः शान्तिदायिने गुरवे सर्वलोकानां नमः प्रणवरूपिणे। नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः। नमस्ते कामराजाय योषित्कामाय ते नमः। दीर्घमायास्वरूपाय महामायापते नमः। सृष्टिमायास्वरूपाय विसर्गाय सम्यायिने रुद्रलोकेशपूज्याय ह्यापदुद्धारणाय च नमो जामलबद्धाय सुवर्णाकर्षणाय ते नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलनकर्मठाय ह्यलक्ष्म्या सर्वदा नमः। नमो लोकत्रेशाय स्वानन्दनिहिताय ते नमः। श्रीबीजरूपाय सर्वकामप्रदायिने नमो महाभैरवाय श्रीरूपाय नमो नमः। धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः। नमः प्रसन्नरूपाय ह्यादिदेवाय ते नमः। नमस्ते मन्त्ररूपाय नमस्ते रत्नरूपिणे। नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः। नमः सुवर्णवर्णाय महापुण्याय ते नमः। नमः शुद्धाय बुद्धाय नमः संसारतारिणे। नमो देवाय गुह्याय प्रबलाय नमो नमः। नमस्ते बलरूपाय परेषां बलनाशिने। नमस्ते स्वर्गसंस्थाय नमो भूर्लोकवासिने। नमः पातालवासाय निराधाराय ते नमः। नमो नमः स्वतन्त्राय ह्यनन्ताय नमो नमः। द्विभुजाय नमस्तुभ्यं भुजत्रयसुशोभिने। नमोऽणिमादिसिद्धाय स्वर्णहस्ताय ते नमः। पूर्णचन्द्रप्रतीकाश वदनाम्भोजशोभिने। नमस्ते स्वर्णरूपाय स्वर्णालङ्कारशोभिने। नमः स्वर्णाकर्षणाय स्वर्णाभाय च ते नमः। नमस्ते स्वर्णकण्ठाय स्वर्णालङ्कारधारिणे। स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः। नमः स्वर्णाभपाराय स्वर्णकाञ्चीसुशोभिने। नमस्ते स्वर्णजङ्घाय भक्तकामदुघात्मने। नमस्ते स्वर्णभक्तानां कल्पवृक्षस्वरूपिणे। चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने। कल्पद्रुमाधः संस्थाय बहुस्वर्णप्रदायिने। भयकालाय भक्तेभ्यः सर्वाभीष्टप्रदायिने। नमो हेमाद्रिकर्षाय भैरवाय नमो नमः। स्तवेनानेन सन्तुष्टो भवलोकेश भैरव। पश्य मां करुणाविष्ट शरणागतवत्सल। श्रीभैरवधनाध्यक्ष शरणं त्वां भजाम्यहम्। प्रसीद सकलान् कामान् प्रयच्छ मम सर्वदा। ॐ नमस्तेऽस्तु भैरवाय ब्रह्मविष्णुशिवात्मने। नमः त्रैलोक्यवन्द्याय वरदाय परात्मने। रत्नसिंहासनस्थाय दिव्याभरणशोभिने। नमस्तेऽनेकहस्ताय ह्यनेकशिरसे नमः। नमस्तेऽनेकनेत्राय ह्यनेकविभवे नमः। नमस्तेऽनेककण्ठाय ह्यनेकान्ताय ते नमः। नमोऽस्त्वनेकैश्वर्याय ह्यनेकदिव्यतेजसे। अनेकायुधयुक्ताय ह्यनेकसुरसेविने। अनेकगुणयुक्ताय महादेवाय ते नमः। नमो दारिद्र्यकालाय महासम्पत्प्रदायिने। श्रीभैरवीप्रयुक्ताय त्रिलोकेशाय ते नमः। दिगम्बर नमस्तुभ्यं दिगीशाय नमो नमः। नमोऽस्तु दैत्यकालाय पापकालाय ते नमः। सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे। अजिताय नमस्तुभ्यं जितामित्राय ते नमः। नमस्ते रुद्रपुत्राय गणनाथाय ते नमः। नमस्ते वीरवीराय महावीराय ते नमः। नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः। नमस्ते घोरघोराय विश्वघोराय ते नमः। नमः उग्राय शान्ताय भक्तेभ्यः शान्तिदायिने। गुरवे सर्वलोकानां नमः प्रणवरूपिणे। नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः। नमस्ते कामराजाय योषित्कामाय ते नमः। दीर्घमायास्वरूपाय महामायापते नमः। सृष्टिमायास्वरूपाय विसर्गाय सम्यायिने रुद्रलोकेशपूज्याय ह्यापदुद्धारणाय च। नमो जामलबद्धाय सुवर्णाकर्षणाय ते। नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलनकर्मठाय ह्यलक्ष्म्या सर्वदा नमः। नमो लोकत्रेशाय स्वानन्दनिहिताय ते। नमः श्रीबीजरूपाय सर्वकामप्रदायिने। नमो महाभैरवाय श्रीरूपाय नमो नमः। धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः। नमः प्रसन्नरूपाय ह्यादिदेवाय ते नमः। नमस्ते मन्त्ररूपाय नमस्ते रत्नरूपिणे नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः। नमः सुवर्णवर्णाय महापुण्याय ते नमः। नमः शुद्धाय बुद्धाय नमः संसारतारिणे। नमो देवाय गुह्याय प्रबलाय नमो नमः। नमस्ते बलरूपाय परेषां बलनाशिने। नमस्ते स्वर्गसंस्थाय नमो भूर्लोकवासिने। नमः पातालवासाय निराधाराय ते नमः। नमो नमः स्वतन्त्राय ह्यनन्ताय नमो नमः। द्विभुजाय नमस्तुभ्यं भुजत्रयसुशोभिने। नमोऽणिमादिसिद्धाय स्वर्णहस्ताय ते नमः। पूर्णचन्द्रप्रतीकाश वदनाम्भोजशोभिने। नमस्ते स्वर्णरूपाय स्वर्णालङ्कारशोभिने। नमः स्वर्णाकर्षणाय स्वर्णाभाय च ते नमः। नमस्ते स्वर्णकण्ठाय स्वर्णालङ्कारधारिणे। स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः। नमः स्वर्णाभपाराय स्वर्णकाञ्चीसुशोभिने। नमस्ते स्वर्णजङ्घाय भक्तकामदुघात्मने। नमस्ते स्वर्णभक्तानां कल्पवृक्षस्वरूपिणे। चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने। कल्पद्रुमाधः संस्थाय बहुस्वर्णप्रदायिने। भयकालाय भक्तेभ्यः सर्वाभीष्टप्रदायिने। नमो हेमाद्रिकर्षाय भैरवाय नमो नमः। स्तवेनानेन सन्तुष्टो भवलोकेश भैरव। पश्य मां करुणाविष्ट शरणागतवत्सल। श्रीभैरवधनाध्यक्ष शरणं त्वां भजाम्यहं। प्रसीद सकलान् कामान् प्रयच्छ मम सर्वदा। ॐ नमस्तेऽस्तु भैरवाय ब्रह्मविष्णुशिवात्मने। नमः त्रैलोक्यवन्द्याय वरदाय परात्मने। रत्नसिंहासनस्थाय दिव्याभरणशोभिने। नमस्तेऽनेकहस्ताय ह्यनेकशिरसे नमः। नमस्तेऽनेकनेत्राय ह्यनेकविभवे नमः। नमस्तेऽनेककण्ठाय ह्यनेकान्ताय ते नमः। नमोऽस्त्वनेकैश्वर्याय ह्यनेकदिव्यतेजसे। अनेकायुधयुक्ताय ह्यनेकसुरसेविने। अनेकगुणयुक्ताय महादेवाय ते नमः। नमो दारिद्र्यकालाय महासम्पत्प्रदायिने। श्रीभैरवीप्रयुक्ताय त्रिलोकेशाय ते नमः। दिगंबर नमस्तुभ्यं दिगीशाय नमो नमः। नमोऽस्तु दैत्यकालाय पापकालाय ते नमः। सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे। अजिताय नमस्तुभ्यं जितामित्राय ते नमः। नमस्ते रुद्रपुत्राय गणनाथाय ते नमः। नमस्ते वीरवीराय महावीराय ते नमः। नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः। नमस्ते घोरघोराय विश्वघोराय ते नमः। नमः उग्राय शान्ताय भक्तेभ्यः शान्तिदायिने गुरवे सर्वलोकानां नमः प्रणवरूपिणे। नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः। नमस्ते कामराजाय योषित्कामाय ते नमः। दीर्घमायास्वरूपाय महामायापते नमः। सृष्टिमायास्वरूपाय विसर्गाय सम्यायिने रुद्रलोकेशपूज्याय ह्यापदुद्धारणाय च नमो जामलबद्धाय सुवर्णाकर्षणाय ते नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलनकर्मठाय ह्यलक्ष्म्या सर्वदा नमः। नमो लोकत्रेशाय स्वानन्दनिहिताय ते नमः। श्रीबीजरूपाय सर्वकामप्रदायिने नमो महाभैरवाय श्रीरूपाय नमो नमः। धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः। नमः प्रसन्नरूपाय ह्यादिदेवाय ते नमः। नमस्ते मन्त्ररूपाय नमस्ते रत्नरूपिणे नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः। नमः सुवर्णवर्णाय महापुण्याय ते नमः। नमः शुद्धाय बुद्धाय नमः संसारतारिणे नमो देवाय गुह्याय प्रबलाय नमो नमः। नमस्ते बलरूपाय परेषां बलनाशिने नमस्ते स्वर्गसंस्थाय नमो भूर्लोकवासिने नमः पातालवासाय निराधाराय ते नमः। नमो नमः स्वतन्त्राय ह्यनन्ताय नमो नमः। द्विभुजाय नमस्तुभ्यं भुजत्रयसुशोभिने नमोऽणिमादिसिद्धाय स्वर्णहस्ताय ते नमः। पूर्णचन्द्रप्रतीकाश वदनाम्भोजशोभिने नमस्ते स्वर्णरूपाय स्वर्णालङ्कारशोभिने नमः स्वर्णाकर्षणाय स्वर्णाभाय च ते नमः। नमस्ते स्वर्णकण्ठाय स्वर्णालङ्कारधारिणे स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः। नमः स्वर्णाभपाराय स्वर्णकाञ्चीसुशोभिने नमस्ते स्वर्णजङ्घाय भक्तकामदुघात्मने नमस्ते स्वर्णभक्तानां कल्पवृक्षस्वरूपिणे चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने कल्पद्रुमाधः संस्थाय बहुस्वर्णप्रदायिने भयकालाय भक्तेभ्यः सर्वाभीष्टप्रदायिने नमो हेमाद्रिकर्षाय भैरवाय नमो नमः। स्तवेनानेन सन्तुष्टो भवलोकेश भैरव पश्य मां करुणाविष्ट शरणागतवत्सल। श्रीभैरवधनाध्यक्ष शरणं त्वां भजाम्यहं। प्रसीद सकलान् कामान् प्रयच्छ मम सर्वदा। ॐ नमस्तेऽस्तु भैरवाय ब्रह्मविष्णुशिवात्मने नमः त्रैलोक्यवन्द्याय वरदाय परात्मने। रत्नसिंहासनस्थाय दिव्याभरणशोभिने नमस्तेऽनेकहस्ताय ह्यनेकशिरसे नमः। नमस्तेऽनेकनेत्राय ह्यनेकविभवे नमः। नमस्तेऽनेककण्ठाय ह्यनेकान्ताय ते नमः। नमोऽस्त्वनेकैश्वर्याय ह्यनेकदिव्यतेजसे अनेकायुधयुक्ताय ह्यनेकसुरसेविने अनेकगुणयुक्ताय महादेवाय ते नमः। नमो दारिद्र्यकालाय महासम्पत्प्रदायिने श्रीभैरवीप्रयुक्ताय त्रिलोकेशाय ते नमः। दिगंबर नमस्तुभ्यं दिगीशाय नमो नमः। नमोऽस्तु दैत्यकालाय पापकालाय ते नमः। सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे। अजिताय नमस्तुभ्यं जितामित्राय ते नमः। नमस्ते रुद्रपुत्राय गणनाथाय ते नमः। नमस्ते वीरवीराय महावीराय ते नमः। नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः। नमस्ते घोरघोराय विश्वघोराय ते नमः। नमः उग्राय शान्ताय भक्तेभ्यः शान्तिदायिने गुरवे सर्वलोकानां नमः प्रणवरूपिणे। नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः। नमस्ते कामराजाय योषित्कामाय ते नमः। दीर्घमायास्वरूपाय महामायापते नमः। सृष्टिमायास्वरूपाय विसर्गाय सम्यायिने रुद्रलोकेशपूज्याय ह्यापदुद्धारणाय च नमो जामलबद्धाय सुवर्णाकर्षणाय ते नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलनकर्मठाय ह्यलक्ष्म्या सर्वदा नमः। नमो लोकत्रेशाय स्वानन्दनिहिताय ते नमः। श्रीबीजरूपाय सर्वकामप्रदायिने नमो महाभैरवाय श्रीरूपाय नमो नमः। धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः। नमः प्रसन्नरूपाय ह्यादिदेवाय ते नमः। नमस्ते मन्त्ररूपाय नमस्ते रत्नरूपिणे नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः। नमः सुवर्णवर्णाय महापुण्याय ते नमः। नमः शुद्धाय बुद्धाय नमः संसारतारिणे नमो देवाय गुह्याय प्रबलाय नमो नमः। नमस्ते बलरूपाय परेषां बलनाशिने नमस्ते स्वर्गसंस्थाय नमो भूर्लोकवासिने नमः पातालवासाय निराधाराय ते नमः। नमो नमः स्वतन्त्राय ह्यनन्ताय नमो नमः। द्विभुजाय नमस्तुभ्यं भुजत्रयसुशोभिने नमोऽणिमादिसिद्धाय स्वर्णहस्ताय ते नमः। पूर्णचन्द्रप्रतीकाश वदनाम्भोजशोभिने नमस्ते स्वर्णरूपाय। स्वर्णालङ्कारशोभिने नमः स्वर्णाकर्षणाय स्वर्णाभाय च ते नमः। नमस्ते स्वर्णकण्ठाय स्वर्णालङ्कारधारिणे स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः। नमः स्वर्णाभपाराय स्वर्णकाञ्चीसुशोभिने नमस्ते स्वर्णजङ्घाय भक्तकामदुघात्मने नमस्ते स्वर्णभक्तानां कल्पवृक्षस्वरूपिणे चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने कल्पद्रुमाधः संस्थाय बहुस्वर्णप्रदायिने भयकालाय भक्तेभ्यः सर्वाभीष्टप्रदायिने नमो हेमाद्रिकर्षाय भैरवाय नमो नमः। स्तवेनानेन सन्तुष्टो भवलोकेश भैरव पश्य मां करुणाविष्ट शरणागतवत्सल श्रीभैरवधनाध्यक्ष शरणं त्वां भजाम्यहं। प्रसीद सकलान् कामान् प्रयच्छ मम सर्वदा। ॐ नमस्तेऽस्तु भैरवाय ब्रह्मविष्णुशिवात्मने नमः त्रैलोक्यवन्द्याय वरदाय परात्मने रत्नसिंहासनस्थाय दिव्याभरणशोभिने नमस्तेऽनेकहस्ताय ह्यनेकशिरसे नमः। नमस्तेऽनेकनेत्राय ह्यनेकविभवे नमः। नमस्तेऽनेककण्ठाय ह्यनेकान्ताय ते नमः। नमोऽस्त्वनेकैश्वर्याय ह्यनेकदिव्यतेजसे अनेकायुधयुक्ताय ह्यनेकसुरसेविने अनेकगुणयुक्ताय महादेवाय ते नमः। नमो दारिद्र्यकालाय महासम्पत्प्रदायिने श्रीभैरवीप्रयुक्ताय त्रिलोकेशाय ते नमः। दिगंबर नमस्तुभ्यं दिगीशाय नमो नमः। नमोऽस्तु दैत्यकालाय पापकालाय ते नमः। सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे। अजिताय नमस्तुभ्यं जितामित्राय ते नमः। नमस्ते रुद्रपुत्राय गणनाथाय ते नमः। नमस्ते वीरवीराय महावीराय ते नमः। नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः। नमस्ते घोरघोराय विश्वघोराय ते नमः। नमः उग्राय शान्ताय भक्तेभ्यः शान्तिदायिने गुरवे सर्वलोकानां नमः प्रणवरूपिणे। नमस्ते वाग्भवाख्याय दीर्घकामाय ते नमः। नमस्ते कामराजाय योषित्कामाय ते नमः। दीर्घमायास्वरूपाय महामायापते नमः। सृष्टिमायास्वरूपाय विसर्गाय सम्यायिने रुद्रलोकेशपूज्याय ह्यापदुद्धारणाय च नमो जामलबद्धाय सुवर्णाकर्षणाय ते नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलनकर्मठाय ह्यलक्ष्म्या सर्वदा नमः। नमो लोकत्रेशाय स्वानन्दनिहिताय ते नमः। श्रीबीजरूपाय सर्वकामप्रदायिने नमो महाभैरवाय श्रीरूपाय नमो नमः। धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः। नमः प्रसन्नरूपाय ह्यादिदेवाय ते नमः। नमस्ते मन्त्ररूपाय। नमस्ते रत्नरूपिणे। नमस्ते स्वर्णरूपाय। सुवर्णाय नमो नमः। नमः सुवर्णवर्णाय। महापुण्याय ते नमः। नमः शुद्धाय बुद्धाय। नमः संसारतारिणे। नमो देवाय गुह्याय। प्रबलाय नमो नमः। नमस्ते बलरूपाय। परेषां बलनाशिने। नमस्ते स्वर्गसंस्थाय। नमो भूर्लोकवासिने। नमः पातालवासाय। निराधाराय ते नमः। नमो नमः स्वतन्त्राय। ह्यनन्ताय नमो नमः। द्विभुजाय नमस्तुभ्यं भुजत्रयसुशोभिने। नमोऽणिमादिसिद्धाय। स्वर्णहस्ताय ते नमः। पूर्णचन्द्रप्रतीकाश वदनाम्भोजशोभिने। नमस्ते स्वर्णरूपाय। स्वर्णालङ्कारशोभिने। नमः स्वर्णाकर्षणाय। स्वर्णाभाय च ते नमः। नमस्ते स्वर्णकण्ठाय। स्वर्णालङ्कारधारिणे। स्वर्णसिंहासनस्थाय। स्वर्णपादाय ते नमः। नमः स्वर्णाभपाराय। स्वर्णकाञ्चीसुशोभिने। नमस्ते स्वर्णजङ्घाय। भक्तकामदुघात्मने। नमस्ते स्वर्णभक्तानां कल्पवृक्षस्वरूपिणे। चिन्तामणिस्वरूपाय। नमो ब्रह्मादिसेविने। कल्पद्रुमाधः संस्थाय। बहुस्वर्णप्रदायिने। भयकालाय भक्तेभ्यः सर्वाभीष्टप्रदायिने। नमो हेमाद्रिकर्षाय। भैरवाय नमो नमः। स्तवेनानेन सन्तुष्टो भवलोकेश भैरव। पश्य मां करुणाविष्ट शरणागतवत्सल। श्रीभैरवधनाध्यक्ष शरणं त्वां भजाम्यहम्। प्रसीद सकलान् कामान् प्रयच्छ मम सर्वदा। ॐ नमस्तेऽस्तु भैरवाय ब्रह्मविष्णुशिवात्मने। नमः त्रैलोक्यवन्द्याय वरदाय परात्मने। रत्नसिंहासनस्थाय दिव्याभरणशोभिने। नमस्तेऽनेकहस्ताय ह्यनेकशिरसे नमः। नमस्तेऽनेकनेत्राय ह्यनेकविभवे नमः। नमस्तेऽनेककण्ठाय ह्यनेकान्ताय ते नमः। नमोऽस्त्वनेकैश्वर्याय ह्यनेकदिव्यतेजसे। अनेकायुधयुक्ताय ह्यनेकसुरसेविने। अनेकगुणयुक्ताय महादेवाय ते नमः। नमो दारिद्र्यकालाय महासम्पत्प्रदायिने। श्रीभैरवीप्रयुक्ताय त्रिलोकेशाय ते नमः। दिगम्बर नमस्तुभ्यं दिगीशाय नमो नमः। नमोऽस्तु दैत्यकालाय पापकालाय ते नमः। सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे। अजिताय नमस्तुभ्यं जितामित्राय ते नमः। नमस्ते रुद्रपुत्राय गणनाथाय ते नमः। नमस्ते वीरवीराय महावीराय ते नमः। नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः। नमस्ते घोरघोराय विश्वघोराय ते नमः। नमः उग्राय शान्ताय भक्तेभ्यः शान्तिदायिने। गुरवे सर्वलोकानां नमः प्रणवरूपिणे। नमस्ते वाग्भवाख्याय। दीर्घकामाय ते नमः। नमस्ते कामराजाय योषित्कामाय ते नमः। दीर्घमायास्वरूपाय महामायापते नमः। सृष्टिमायास्वरूपाय विसर्गाय सम्यायिने रुद्रलोकेशपूज्याय ह्यापदुद्धारणाय च नमो जामलबद्धाय सुवर्णाकर्षणाय ते नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलनकर्मठाय ह्यलक्ष्म्या सर्वदा नमः। नमो लोकत्रेशाय स्वानन्दनिहिताय ते नमः श्रीबीजरूपाय सर्वकामप्रदायिने नमो महाभैरवाय श्रीरूपाय नमो नमः। धनाध्यक्ष नमस्तुभ्यं शरण्याय नमो नमः। नमः प्रसन्नरूपाय ह्यादिदेवाय ते नमः। नमस्ते मन्त्ररूपाय नमस्ते रत्नरूपिणे नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः। नमः सुवर्णवर्णाय महापुण्याय ते नमः। नमः शुद्धाय बुद्धाय नमः संसारतारिणे नमो देवाय गुह्याय प्रबलाय नमो नमः। नमस्ते बलरूपाय परेषां बलनाशिने नमस्ते स्वर्गसंस्थाय नमो भूर्लोकवासिने नमः पातालवासाय निराधाराय ते नमः। नमो नमः स्वतन्त्राय ह्यनन्ताय नमो नमः। द्विभुजाय नमस्तुभ्यं भुजत्रयसुशोभिने नमोणिमादिसिद्धाय स्वर्णहस्ताय ते नमः। पूर्णचन्द्रप्रतीकाश वदनाम्भोजशोभिने नमस्ते स्वर्णरूपाय स्वर्णालङ्कारशोभिने नमः स्वर्णाकर्षणाय स्वर्णाभाय च ते नमः। नमस्ते स्वर्णकण्ठाय स्वर्णालङ्कारधारिणे स्वर्णसिंहासनस्थाय स्वर्णपादाय ते नमः। नमः स्वर्णाभपाराय स्वर्णकाञ्चीसुशोभिने नमस्ते स्वर्णजङ्घाय भक्तकामदुघात्मने नमस्ते स्वर्णभक्तानां कल्पवृक्षस्वरूपिणे चिन्तामणिस्वरूपाय नमो ब्रह्मादिसेविने कल्पद्रुमाधः संस्थाय बहुस्वर्णप्रदायिने भयकालाय भक्तेभ्यः सर्वाभीष्टप्रदायिने नमो हेमाद्रिकर्षाय भैरवाय नमो नमः। स्तवेनानेन सन्तुष्टो भवलोकेश भैरव पश्य मां करुणाविष्ट शरणागतवत्सल श्रीभैरवधनाध्यक्ष शरणं त्वां भजाम्यहम्। प्रसीद सकलान् कामान् प्रयच्छ मम सर्वदा। इति श्री स्वर्णाकर्षण भैरव स्तोत्रं सम्पूर्णम्।